ॐ येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टुपसङ्ख्यानवति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिर्यङ्काशिका नाम व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् विशिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। इदानीं कित्प्रकरणम् आरब्धं वर्तते। तत्र हनः सिच् इति इदमेकं सूत्रम्। एतावत्पर्यन्तं किं किं दृष्टं? लिङ्सितावात्मनेपदेषु इति सूत्रम् आरभ्य लिङ्लकारस्य आत्मनेपदे वर्तमानस्य लिङ्लकारस्य एवम् आत्मनेपदे परतः विद्यमानस्य सिच् अनयोः कित्वं विहितं सूत्रकारेण लिङ्सितौ आत्मनेपदेषु। यदा तौ जलादि भवतः तदा कितौ भवतः इति उक्तं वर्तते। इदानीम् एवम् अनुवर्तमाने लिङ्सितौ आत्मनेपदेषु उश्च वागमः इति एवं सर्वत्र लिङ् अन्यत् सिच् इति अनुवर्तेते। एवम् अनुवर्तमाने सत्यपि पुनः सिच् इति करोति। किमर्थं? लिङ्गः निवृत्त्यर्थं। लिङ् इत्यस्य अनुवृत्तिर्माभूत् केवलस्य सिचः कित्वम् इष्यते। इतः परं लिङ् नानुवर्तते, केवलं सिच् इत्युक्ते लुङ्लकारे कित्वं विधीयते। आशीर्लिङ्लकारे विधीयमानं कित्वम् एतावत्पर्यन्तम् आसीत्। हनस्सिच् इति सूत्रस्य पूर्वतरसूत्रपर्यन्तं वागमः इति सूत्रपर्यन्तम् आसीत्। इतः परं केवलस्य सिचः कित्वं विधीयते। पश्यामः पदच्छेदः कथं भवति। हनः इति पञ्चमी विभक्तिः एकवचनं, सिच् इति प्रथमा विभक्तिः एकवचनं। किम् अनुवर्तते? कित् इति अनुवर्तते। आत्मनेपदम् इत्यपि अनुवर्तते, परन्तु अत्र तस्य सम्बन्धः नास्ति। पश्यामः इत्युक्ते आत्मनेपदम् इति किमर्थमपेक्षणीयम्? परस्मैपदे मा भूत् इत्येवम् अर्थं खलु। आत्मनेपदम् इति विशेषणं किमर्थं देयम् इति चेत् परस्मैपदे परे सिचः कित्वं मा भूत्, केवले आत्मनेपदे परे एव स्यात् इत्येवमर्थम् आत्मनेपदेषु इति अनुवर्तनीयम् इति चेत् अत्र महान् उपयोगः नास्ति तस्य आत्मनेपदस्य अनुवर्तने। आत्मनेपदेषु इत्यनुवर्तमाने किमपि महान् उपयोगः नास्ति। कथम् इति पश्यामः। का वृत्तिः? हनः सिच्। हनः हन्तेः धातोः परः, सिच् किद् भवति। हन्तेः धातोः परः यः सिच् अस्ति सः किद् भवति, सिच् प्रत्ययः किद् भवति इति सूत्रार्थः। हन् धातुः कीदृशः अस्ति? परस्मैपदी अस्ति, एवं वा? हन्ति, हतः, घ्नन्ति इति अदादिगणे पठितः अयं हन् धातुः। अयं परस्मैपदी वर्तते, परन्तु यदा अयं धातुः आङ् पूर्वः भवति तदा आत्मनेपदं लभते। सूत्रम् आङ्गु यमहनः इति सूत्रम्। आङ् पूर्वकस्य यमधातोः हनधातोश्च परः आत्मनेपदं भवति इति सूत्रम्। सोऽयं विषयः। इदानीं लुङ्लकारे परे हन् इत्यस्य कोऽपि आदेशः भवति वा? वदादेशः। सूत्रं हनो वद लिङि लुङि च। लुङि च। हनो वध लिङि, अनन्तरं सूत्रं लुङि च। लुङि च परे हनः किं भवति? वध इति आदेशो भवति इत्यर्थः। इदानीम् उदाहरणानि पश्यन्तु। आहत, आहसाताम्,
आहसत इति लुङ्लकारे इदं रूपं। वस्तुतः अत्र वधादेशेन भाव्यं खलु। अनोवध लिङि लुङि च लुङि परे हन्तेः वधादेशो भवति इति सूत्रमस्ति। परन्तु अत्र वधादेशः न श्रूयते, न दृश्यते खलु इति चेत् अस्य अनन्तरम् एकं सूत्रं वर्तते, लुङि च आत्मनेपदेषु अन्यतरस्याम् इति। हनोवध लिङि लुङि च आत्मनेपदेष्वन्यतरस्याम् इति एकं सूत्रम्। इत्युक्ते हन्तेः अथवा हनधातोः लुङ्लकारे परे वधादेशो भवति, परम् यदि आत्मनेपदं भवति तदा वधादेशः विकल्पेन भवति लुङ्लकारे। आत्मनेपदं कथं स्यात् इति चेत् आङोयमहनः इति आत्मनेपदं विधीयते। एवं च हनधातोः आङ्पूर्वकस्य हनधातोः आत्मनेपदं तत्र लुङ्लकारः, लुङ्लकारे परे विकल्पेन वधादेशः, यस्मिन् पक्षे वधादेशः नास्ति तदा नकारस्य अथवा सिचः कित्वम् अनेन विधीयते। हनः सिच् कोऽर्थः, हनधातोः परः सिच् किद् भवति इति। अवगतं वा? सिचः कित्वं भवति। सिचः कित्वेन किं प्रयोजनं? सिचः कित्वे किं प्रयोजनं? वृद्धि निषेध। आत्मनेपदे नकारस्य लोपः। सत्यं। पुनः नकारस्य लोपः। नकारस्य लोपः। साधु। अत्र आत्मनेपदे परे वृद्धिः न प्राप्नोति, वृद्धेः प्रसङ्गः नास्ति। कुत्र भवति वृद्धिः? सिचिवृद्धिः परस्मैपदेषु। वदव्रज हलन्तस्य अचः, एतत् सर्वं तत्र परस्मैपदपरे सिचिपरे वृद्धिर्भवति। अत्र तु आत्मनेपदम्, अतः अत्र वृद्धेः प्रसङ्गः एव नास्ति, प्रसक्तिरेव नास्ति। अत्र तावत् सिच् इत्यस्य कित्वे सति अनुनासिकलोपो भवति, नकारस्य लोपः भवति। हन् इति नकारस्य लोपः भवति। सूत्रम् अनुदात्तोपदेश वणति तणोत्यादीनाम् अनुनासिकलोपो जलिकिङ्। एतेन सूत्रेण अत्र नकारस्य लोपः भवति। इदमेकं प्रयोजनं। सिचः कित्वात् अनुदात्तोपदेश इति अनुनासिकलोपो भवति। इदमेव उदाहरणम्। आहत, आहसाताम्, आहसत इति रूपम्। अवगतं वा? अत्र आहत इति कथं भवति? आङ्पूर्वकः हन्, आत्मनेपदं भवति। आहन्त, आङोयमहनः इति आत्मनेपदम्। अनन्तरं लुङ्लकारः, मध्ये सिच्, आहन् सिच् त, अग्रे हनस्सिच् इति कित्वं। हनः उत्तरस्य सिचः कित्वं भवति इति। अतः सिचः कित्वात् अनुदात्तोपदेशवनति तनोत्यादीनाम् इति नकारस्य लोपः। आह स त, अग्रे ह्रस्वादङ्गात्। साधु। ह्रस्वादङ्गात् इति सकारस्य लोपः। आहत, आहत इति रूपम्। आहत, आहसाताम्, आहसत। अत्र जल्परकत्वाभावात्, आताम् इत्यत्र जल्परकत्वाभावात् सकारस्य लोपः न भवति। आहत, आहसाताम्, आहसत इति रूपम्। अवगतं वा? लिङ्सिचौ इत्यनुवृत्तेः पुनः सिज्ग्रहणं किमर्थम्? पूर्वतनं सूत्रमासीत् किमिति? लिङ्सिचावात्मनेपदेषु इति। तदनुवर्तते खलु। लिङ्सिचौ इति अनुवृत्तेः पुनः सिच् इति पुनः वक्तव्यं। किमर्थं वक्तव्यम् इति चेत् उच्यते सिज्ग्रहणं लिङ्निवृत्त्यर्थम्। उत्तरत्र अनुवृत्तिः मा भूत् इति। उत्तरत्र अत्रापि अग्रेपि लिङ् इत्यस्य अनुवृत्तिः मा भूत्, केवलस्य सिचः एव अनुवृत्तिः स्यात् इत्येवम् अर्थम् अत्र पुनः सिज् ग्रहणं कृतम्। अस्तु। हन् धातोः अयं लुङ्लकारः वर्तते। अत्र किं किं भवति? हन् धातुः
परस्मैपदी अपि अस्ति, आत्मनेपदी अपि अस्ति। कदा आत्मनेपदी भवति? यदा अयम् आङ्पूर्वः भवति। आङ्पूर्वः आङ्मो यमः नः इति सूत्रेण आत्मनेपदी भवति। यदा परस्मैपदं तदा लुङि च इति नित्यं वधादेशः। हनो वधलिङि लुङि च इति नित्यं वधादेशः परस्मैपदे। आङ्पूर्वः यदा आत्मनेपदं भवति तदा आत्मनेपदेष्वन्यतरस्यामिति विकल्पेन वधादेशो भवति। यस्मिन् पक्षे वधादेशः नास्ति, हन् इत्येव रूपं, तदा इदं सूत्रं प्रवर्तते, हनस्सिच्। वदादेशे कृते, वदादेशपक्षे तावत् कित्वस्य किमपि प्रयोजनं नास्ति। कित्वेन किमपि प्रयोजनं नास्ति कित्वविधानात्। अतः यदा हन् रूपः एव भवति, धातोः स्वरूपः स्वरूप एव स्थानं भवति, तदा कित्वस्य प्रयोजनं वर्तते। एतेन हन धातोः परस्मैपदे किं रूपम्? अवधीत्, अवधिष्टाम्, अवधिषुः, अवधीः, अवधिष्टम्, अवधिष्ट, अवधिशम्, अवधिष्व, अवधिष्म इति यदा वधादेशो भवति लुङ्लकारे परस्मैपदे च, अतः परस्मैपदे इदं रूपं। यदा आङ्पूर्वः भवति तदा आवधिष्ट इति आत्मनेपदम्, आङ्मो यमः नः इति। आवधिष्ट, आवधिशाताम्, आवधिशत इति स्यात्, क्षम्यताम्, आवधिशन्त इति, अथवा आवधिशन्त इति भवति। आवधिशत इति, आवधिशन्त इति न, आवधिशत। आवधिष्ठाः, आवधिशाताम्, आवधिध्वम्, आवधिषि, अवधिध्वम् नहीं होगा? हाँ, भ हो जाएगा ना? अयम् इकारः, इटः इकारः, इण् परः इट्, तस्मात् परः विकल्पः। अयम् इण् नास्ति खलु, धकारः। इणश्रीध्वं लुङ्लिटां ध्वङ्गात् इत्यस्य अनन्तरं विभाषेटः इति एकं सूत्रं वर्तते। ओके। इणः परः यः इट्, तस्मात् परं परस्य ध्वम् इति धकारस्य मूर्धन्यादेशो भवति इति अस्ति। अत्र धकारः इण् नास्ति। एवम् आवधिध्वम्, अग्रे आवधिषि, आवधिष्वहि, आवधिष्मति, एतत् उभयं तावत् वधादेशपक्षे। परस्मैपदे तावत् नित्यं वधादेशः, आत्मनेपदे यदा वधादेशपक्षः अस्ति तदा इदं रूपम्। अत्रापि हनस्सिच् इति सूत्रस्य किमपि प्रयोजनं नास्ति। हनस्सिच् इति सूत्रं तावत् अत्र प्रवर्तते यदा वधादेशो न भवति, वधादेश अभावपक्षः, तदा हनस्सिच् इति कित्वात् न लोपः। आहत, आहसाताम्, आहसत, आहथाः, आहसाथाम्, आहध्वम्, आहसि, आहस्वहि, आहस्महि इति रूपम्। अवगतं वा? आम्। एतेन हनस्सिच् इति सूत्रम्। अच्छा, इह किम् आत्मनेपदं न अनुवर्तते, यतोहि पूर्वस्मिन् सूत्रे आत्मनेपदेषु इति अनुवर्तते स्म। अत्रापि आत्मनेपदे एव उदाहरणानि प्रदर्श्यन्ते, एवं वा? पश्यन्तु, अत्र कित्वात् न लोपः कुत्र भवति इति चेत् आत्मनेपदे भवति, एवं वा? आम्। एवम् आत्मनेपदस्य उपयोगः अस्ति, परन्तु वृत्तिकारः आत्मनेपदम् इत्यस्य आत्मनेपदेषु इति आत्मनेपदेषु सप्तम्यन्तस्य पदस्य उपयोगं न कृतवान् वृत्तौ। अतः पृच्छते, इह किम् आत्मनेपदम् इति नानुवर्तते अथवा आत्मनेपदेषु इति नानुवर्तते इति चेत् आत्मनेपदम् इति उत्तरार्थम् अनुवर्तते। अग्रिमसूत्रे अस्य उपयोगः अस्ति। इह तु परस्मैपदे हन्तेः वधभावस्य नित्यत्वात् कित्वस्य प्रयोजनं नास्ति। लुङ्लकारे तावत् लुङि च इति परस्मैपदे नित्यं वधादेशो भवति। वधादेशे सति नकारः नास्ति इति कारणेन किं नास्ति, किमपि प्रयोजनं नास्ति। अतः प्रयोजनाभावात् परस्मैपदव्यावृत्त्यर्थम् आत्मनेपदं कर्तव्यम् इति नियमः नास्ति। हनस्सिच् इति सूत्रं तावत्
आत्मनेपदे एव प्रवर्तते, परस्मैपदे तस्य प्रसक्तिरेव नास्ति। कुतः? कित्वस्य किमपि प्रयोजनं नास्ति। पर अगर हो भी जाए तो भी कुछ फर्क नहीं पड़ेगा। हाँ, right। नाम शब्दस्य उपयोगः विशेषणार्थं वक्तव्यम्, एवं वा? आत्मनेपदम् इति पदं किमर्थम् उपयुज्यते इति चेत् परस्मैपदव्यावृत्त्यर्थम् इति वक्तव्यम्, एवं वा? तत्र एकः नियमः वर्तते, सर्वे शब्दाः अवधारणार्थाः इति। वाक्ये ये शब्दाः प्रयुज्यन्ते ते सर्वे अवधारणार्थाः इति। अवधारणं नाम नियमनम्। उदाहरणार्थम् एकं वाक्यं वदामि, देवदत्तः ग्रामं गच्छति इति। अत्र ग्रामं गच्छति इति प्रयोगे सति सर्वेषां ग्रामगमने अथवा ग्रामगमनं सम्भवति, एवं वा? तत्र न ज्ञायते कः गच्छति इति। अतः देवदत्तशब्दप्रयोगेण देवदत्तः एव गच्छति, न रामः, न कृष्णः, न वासुदेवः इति, एवं वा? एवं देवदत्तः गच्छति इति वाक्ये किं भवति? ग्रामं गच्छति, नगरं गच्छति, सभां गच्छति, वनं गच्छति, एवं बहूनां क्रमणां सम्भवे सति ग्रामं गच्छति इत्यत्र ग्रामशब्दस्य उपयोगः किं करोति? गाँव जाता है, कहीं और नहीं जाता। अन्यं व्यावर्तयति, एवं वा? ग्राममेव गच्छति नान्यत्र इति। अस्ति वा एवम्? आम्। एवं गच्छति इति शब्दप्रयोगेण किं ज्ञायते? गमनक्रियामेव करोति, हसनक्रियां न इति। अन्यां क्रियां न करोति, केवलं गमिक्रियां करोति इति गच्छति इति शब्दव्यवहारेण अवधारणं दृश्यते, एवं वा? देवदत्तः एव ग्राममेव गच्छत्येव इत्येव अर्थः। देवदत्तः ग्रामं गच्छति इति यद्यपि अत्र एव शब्दाः न सन्ति, एकैकस्य शब्दस्य अनन्तरम् एव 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 इति नास्ति, तथापि अवधारणं तु दृश्यते वाक्ये। तो एव शब्द हर एक शब्द के साथ जोड़ सकते हैं ना? देवदत्तः एव ग्रामं गच्छति, अथवा देवदत्तः ग्रामम् एव गच्छति। वो एक एव शब्द जो है वो हर एक पद के साथ जुड़ता ही जा रहा है, आप एव बोले ना बोले। हाँ, वाक्यस्य व्यवहारः किमर्थं जायते, वाक्यव्यवहारः कथं भवति अथवा किमर्थं भवति इति चेत् सन्देहव्यावृत्त्यर्थं खलु। मम मनसि यः आशयः आसीत् अथवा अस्ति तम् आविष्कर्तुं वाक्यप्रयोगं करोमि, एवं वा? वाक्यप्रयोगः भावस्य आविष्कारः कर्तुं क्रियते वाक्यप्रयोगः, परन्तु मम मनसि अयमेव आशयः अस्ति इत्येवमर्थं खलु शब्दान् प्रयुङ्क्ते जनाः। इत्युक्ते तत्र अयमेव आशयः अन्यः न इत्येवमर्थं शब्दान् प्रयुङ्क्ते। इत्युक्ते अवधारणम् एकैकस्य शब्दस्य अन्ते अस्ति, अयमेव आशयः इति। एवं परस्मैपदेषु अथवा आत्मनेपदेषु इति उक्ते परस्मैपदेषु न इति परस्मैपदव्यावृत्त्यर्थम् आत्मनेपदं वक्तव्यं, परस्मैपदेषु एव इति, एवं वा? हनधातोः परः सिच् प्रत्ययः कित् भवति, परस्मैपदे नाम आत्मनेपदेषु एव इति वक्तव्यम्। एव शब्द नहीं है पर फिर भी उसको इंक्लूड करना चाहिए। हाँ, वो क्या है, आत्मनेपद यहाँ पर आकर परस्मैपद को व्यावृत्त नहीं कर रहा है, क्योंकि परस्मैपद में हनस्थित प्रवृत्ति ही नहीं होगा, क्योंकि हन रूप मिलता ही नहीं है परस्मैपद में, वो सदा ही वधादेश को प्राप्त हो जाता है। अतः परस्मैपद व्यावृत्त्यर्थम् आत्मनेपदम् आत्मनेपदेषु इति वक्तव्यम् इति नास्ति। एवमेव यथार्थकथनं कर्तुम् उपयुक्तुं शक्यते, परन्तु परस्मैपदव्यावृत्त्यर्थं वक्तव्यम् इति नास्ति। क्वचित् यथार्थकथनं कर्तुमपि उच्यते शब्दाः,
उच्यन्ते शब्दाः। तस्मिन् अर्थे आत्मनेपदेषु इति वक्तुं शक्यते, परन्तु व्यावृत्तिः प्रयोजनम् इति चेत् नास्ति किल। अवगतं वा? इसमें एक्चुअली परस्मै पद में हण का वद आदेश हो जाता है एक्चुअली। हण हाँ। धातु ही नहीं है एक्चुअली, उसको आदेश हो जाता है, इसीलिए वो हमेशा वो सिच का कित होगा ही नहीं एक्चुअली। हाँ, क्योंकि वद क्योंकि हन रूप मिलेगा तो ये सिच को कित करेगा। इसको हम हन रूप मान सकते हैं कब? स्थानीय उद्भाव से, वो आदिदेशिक होगा। जब ये एक जगह पे जहां पर आत्मनेपद में सिच हन का कोई वधादेश हो ही नहीं रहा हो, वहां जब आपको साक्षात हन मिल रहा हो, हम स्थानीय उद्भाव से आदिदेशिक वध को हन कैसे क्यों माने, है ना? सो इधर आत्मनेपद अनुवृत्ति आने का जरूरत नहीं है एक्चुअली। नहीं है। तदेव उच्यते कित्वस्य प्रयोजनं नास्ति। आत्मनेपदम् अनुवर्त्य परस्मैपदस्य व्यावृत्तिं करोमि आत्मनेपद उपयोगेन इति वक्तुं नास्ति, वक्तव्यमिति नास्ति। आत्मनेपदं तु स्वयम् अत्र न प्रवर्तते। क्षम्यतां, परस्मैपदम् इति अत्र स्वयं नास्ति उपयोगः। अस्तु, एतेन हनः सिच् इति सूत्रं सम्यक्। हन् धातोः परः सिच् किं भवति? सिच् भवति। उदाहरणम् आहत, आहसात, आहसत। अस्तु, हनः सिच् तस्य अनन्तरं यमोगन्धने। यमोगन्धने यमधातोः किं भवति? यमधातोः परः सिच् किद् भवति कदा? आत्मनेपदे परे। कस्मिन् अर्थे? गन्धने अर्थे। यमः पंचमी एकवचनं, गन्धने सप्तमी एकवचनं। किं किमनुवर्तते? सिच् कित् आत्मनेपदेषु। यमः यमधातोः परः पंचमी भक्तिः। यमधातोः परः आत्मनेपदेषु परतः कित् प्रत्ययः सिच् प्रत्ययः किं भवति? किद् भवति। कदा भवति? गन्धने अर्थे वर्तमानः यदा भवति। यमधातुः यदा गन्धने अर्थे वर्तमानो भवति तदा एवं भवति। का वृत्तिः? यमेः धातोः गन्धने वर्तमानात् परः सिच् प्रत्ययः किद् भवति आत्मनेपदेषु परतः। अवगतं वा? आम्। यमधातुः यदा गन्धनार्थको भवति तदा। गन्धनं नाम, गन्धनं सूचनं। सूचनं नाम परेण प्रच्छाद्यमानस्य अवध्यस्य आविष्करणम्। परेण प्रच्छाद्यमानस्य, प्रच्छाद्यमानस्य नाम छुपा हुआ, छुपा हुआ, जो ढका हुआ, अनावृत हुआ। यत् अवध्यम् अस्ति, यत् वक्तव्य योग्यं नास्ति, अवध्यम् अस्ति, तस्य आविष्करणं न करोति, तस्य सूचनम् इत्यर्थः। नाम one who reveals the secret, तस्य सूचनम् इति उच्यते। यत् वक्तव्ययोग्यं नास्ति तद् यदि वदति अन्यः तस्य सूचनं गन्धनम् इति उच्यते। अस्मिन् अर्थे यदा यमधातुर्भवति, अस्मिन् अर्थे गन्धनम् इत्यस्मिन् अर्थे यदा यमधातुर्भवति तदा सिच् प्रत्ययः किद् भवति इति उच्यते। गंधन शब्द गंध से संबंध नहीं है क्या? गंधन अस्मिन् अर्थे तावत् तथा नास्ति। गन्धनं सूचनम् इति। ओके। अरे यमधातुः कस्मिन् अर्थे प्रसिद्धः? यम उपरमे इत्यस्मिन् अर्थे प्रसिद्धः। एवं वा? यम उपरमे इति द्वादौ पठितः वर्तते अयं धातुः, यमधातुः। उपरमे नाम, उपरमः नाम उपरतिः अथवा विरतिः। विरतिर्नाम
विहितकर्मणां वैराग्य। विधिना परित्यागः। विधिना यत्र परित्यागः भवति विहितकर्मणः तदा तत्र विरतिः अथवा उपरतिः इति शब्दस्य प्रयोगः अस्ति। अस्मिन् अर्थे यमधातुर्वर्तते। परन्तु गन्धनम् अथवा सूचनम् इत्यस्मिन् अर्थे धातु न नाम अस्मिन् अर्थे न पठितः एव अयं धातुः यम उपरमे इति। यमसूचने अथवा यमगन्धने इति न पठितम् एवं वा? यम उपरमे इति पठितः धातुः कथं गन्धने वर्तेत? कथम् उपरमे पठितः गन्धने विद्येत इति चेत् अनेकार्थाः धातवः धातवः अनेकार्थकाः भवन्ति। परं तर्हि अत्र यम उपरमेति अर्थनिर्देशः क्रियते खलु इति चेत् अर्थनिर्देशनं क्रियते तु प्रायिकं। प्रायिकं नाम प्रायेण बहुत्र अस्मिन् अर्थे उपयुज्यते, अन्येपि अर्थाः सन्ति अस्य धातोः। अर्थनिर्देशं तु प्रायिकं। बाहुल्येन मतलब बहुत्र उपरमे मतलब प्रयुज्यते, अनेकेपि अर्थाः भवन्ति। अतः एव गच्छति इत्यस्य आ उपसर्गपूर्वे अन्ये एव अर्थाः। प्रायिकं मतलब कः अर्थः? स्था इत्यस्य कः अर्थः? तिष्ठति, गतिनिवृत्तिः इत्यर्थः। स्था गतिनिवृत्तौ इति। प्रस्थानम् अस्य कः अर्थः? जाना, गमनम् इत्यर्थः। गमनम्। तस्य कः अर्थः आसीत्? स्था धातोः गमननिवृत्तिः आसीत्, गतिनिवृत्तिः आसीत्। यदा प्र उपसर्गपूर्वको भवति तदा अर्थः विपरिणम्यते। इत्युक्ते प्रशब्दस्य अयमर्थः इति न, एवं वा? धातुरेव तमर्थं वक्ति, गमनम् अगमनम् उभयमर्थं। प्र इति उपसर्गः तं द्योतयति, अस्मिन्नेव अर्थे अयं धातुः इदानीम् उपयुक्तः इति। प्रस्थानम् इत्यत्र स्था धातोरेव अर्थः गतिः इति, गमनं करोति अथवा गन्तुम् आरभते। परन्तु अयमर्थः अयमेव अर्थः अस्ति इदानीम् इति द्योतयितुं प्र इति उपसर्गस्य योगः अस्ति। अवगतं वा? एवं च उपसर्गाः द्योतकाः इति पक्षः। धातोरेव अनेके अर्थाः सन्ति। एवम् अनेकार्थाः धातवः, अतः अनेकार्थत्वात् धातूनाम् उपरमे प्रसिद्धे, उपरमे इत्यस्मिन् अर्थे प्रसिद्धः अयं यमधातुः गन्धने अर्थे अपि वर्तते। यस्मिन् यदा गन्धने अर्थे भवति तदा सिचः कित्वं भवति। उदाहरणानि: उदायत, उदायसाताम्, उदायसत इति रुद्रम्। आङ्पूर्वकः यमधातुः आत्मनेपदी भवति, एवं वा? आङो यमहनः इत्युक्तम्। यमधातोः आङ् उपसर्गपूर्वकः यमधातुः किं भवति? आत्मनेपदी भवति। आङो यमहनः। अतः आङ्पूर्वकः उत् आङ्पूर्वकः यमधातुः आत्मनेपदी जातः। यदा आत्मनेपदं भवति तदा सिचः कित्वं भवति। लुङ्लकारे सिचः कित्वं भवति। सिचः कित्वात् यम इति मकारस्य लोपः जायते, अनुदात्तोपदेश वनतितनोत्यादीनाम्। अतः उदायत, उदायसाताम्, उदायसत। ये अनुदात्त उपदेश धातु है, इसीलिए उपदेश में अनुदात्त इत्युक्ते अनिट् पठितः इत्यर्थः। अनिट् पठितः जो अनिट् धातु है, यन्ता, यन्तारो, यन्तारः, यही तो रूपन्ति उसके। तो उदायत अस्य कः अर्थः इति चेत् सूचितवान्, अवद्यम् उक्तवान्
इति अवध्यम् आविष्कृतवान् इत्यर्थः। यत् वक्तव्ययोग्यं नास्ति तम् आविष्कृतवान्, तं प्रकटितवान् इत्यर्थः। उदायत, उदायसाताम् उदायसत। सिचः कित्वात् अनुनासिकलोपः, यम् इति मकारस्य लोपः जायते, कित्वात् अनुनासिकलोपः। आङ्गो यमानः इति आङ्पूर्वकात् अकर्मकात् यमः आत्मनेपदम् सूचितवान्, गन्धं कृतवान्। रामानुजाचार्यस्य चरित्रे अयमेकः प्रसङ्गः वर्तते। सः अष्टाक्षरी मन्त्रस्य उपदेशं स्वीकरोति आचार्याः। तेषां कृते एकः नियमः आसीत्, किमिति चेत् न आविष्करणीयम्, अन्येभ्यः सर्वेभ्यः न देयम् इति कश्चन नियमः आसीत् तेषां। परन्तु ते किं कुर्वन्ति, ते गोपुरस्य उपरि गत्वा स्थित्वा सर्वान् आहूय स्वीकुर्वन्तु, अयं मूलमन्त्रः प्राप्तः वर्तते, सर्वे वैकुण्ठं प्राप्नुवन्तु इति कृत्वा उदायत आचार्यः मूलमन्त्रम् इति वक्तुं शक्यते। सूचितवान् यद् अवध्यमस्ति, वक्तव्ययोग्यं नास्ति इति एवं गुरुणा आदिष्टः आसीत्, परं तं सूचितवान् सर्वेभ्यः, उदायत। ये किस ग्रंथ में ये आया है? ये जो रामानुजाचार्य का आपने रेफरेंस दिया, उदायत वहां यूज किया है, कहाँ पे, किस ग्रंथ में आया ये? उनके चरित्र में है ऐसे। ये मंत्र रहस्य है, पर फिर भी रामानुजाचार्य बता दिया, सबको बता देते हैं, इसीलिए उदायत। उदायत मंत्रम उदायत आचार्यः एवं वक्तुं शक्यते। भवतु आङ्गो यमानः। प्रत्युदाहरणानि। गन्धने इति किम्? इति गन्धने इति नास्ति, केवलं यमः इति अस्ति। यमो गन्धने इत्यत्र गन्धने नास्ति, केवलं यमः इति अस्ति। तदा किं स्यात्? उदायंस्तपादम् उदायंस्तकूपादुदकम् इत्यस्मिन् अर्थे अपि किं स्यात्? सिचः कित्वं स्यात्। उदायंस्त इत्यत्र अनुनासिकस्य लोपः नास्ति, एवं वा? उदायंस्तपादम् उदायंस्तकूपात् उदकम् इत्यत्र आत्मनेपदम् अस्ति, परं गन्धनार्थः नास्ति। गन्धनार्थाभावात् अत्र यमधातोः अनुनासिकस्य लोपः न भवति, कित्वं न भवति, अतः अनुनासिकलोपो न भवति। को अर्थः तर्हि उदायनस्त इत्यत्र इति चेत् उद्धृतवान् इत्यर्थः। तर्हि अत्र आत्मनेपदं कथं? यतोहि अकर्मकात् इति उच्यते। आङ्गोयमहनः इत्यस्मिन् सूत्रे अकर्मकात् इति अनुवर्तते। यदा अयम् आङ्पूर्वकः यमधातुः अकर्मकः भवति तदा भवति आत्मनेपदम् इत्युक्तं। परन्तु अत्र पादम् उदकम् इति कर्म विद्यते खलु, सकर्मकः अयं, कथम् आत्मनेपदम् इति चेत् सकर्मकत्वे अपि समुदाङ्भ्यो यमो ग्रन्थे इति आत्मनेपदं भवति। सम् उत् आङ् एभ्यः परः यमधातोः अग्रन्थे, ग्रन्थार्थे ग्रन्थार्थात् भिन्ने अर्थे किं भवति? आत्मनेपदं भवति इत्युक्तम्। अत्र उद्धरणम् अर्थः, निष्कासनम् अर्थः। अस्मिन् अर्थे सम् उत् आङ् पूर्वः यमधातुः आत्मनेपदं लभते। अतः आत्मनेपदं तु अस्ति, परं यमधातुः गन्धने नास्ति। अवगतं वा? वार्तिक है क्या? सकर्मकत्वे भी? नहीं, उसमें ये है वृत्ति में ही वाक्य 1375 ये समुदाङ्भ्यो यमो ग्रन्थे 1375। हाँ, ये सूत्र है, समुदाङ्भ्यो यमो ग्रन्थे इति सूत्रम्। अतः सकर्मकेषु करोति यमधातोः आत्मनेपदम्, इदं सूत्रम् एतथा।
यमधातोः परः आत्मनेपदं भवतु इति इदं सूत्रं शास्ति। कदा? सकर्मके। सकर्मकात् यमः, अकर्मकात् यमः तावत् आङ्मो यमः न इति सूत्रमस्ति एव। यदा यमधातुः अकर्मको भवति तदा तु आत्मनेपदं सिद्ध्यति आङ्मो यमः न इति। यदा यमधातुः सकर्मकः अस्ति तदापि आत्मनेपदं भवति एतेषु अर्थेषु। अथवा अस्मिन् ग्रन्थे अर्थे सम् उत आङ् इत्येभ्यः परः। इसमें समुदांग्यो यमो ग्रंथे इस सूत्र में सकर्मक अनुवृत्ति से आ रहा है? नहीं, वो यहाँ पर अकर्मकात की अनुवृत्ति नहीं है। अच्छा, अकर्मकात का अनुवृत्ति नहीं है। पादम् उदायंस्त पादम् उद्धृतवान् इत्यर्थः। पादम उद्यतमान, उठाया उसने, निकाला। अच्छा अच्छा, उठाना, निकालना। कर्दमात् पादम उदायंस्त, जो कीचड़ था उसमें से अपने चरण पैर को हटाया, उदायंस्त उद्धृतवान्। उदायंस्त कूपात् उदकम्, उदकं कूपात् उदायंस्त उद्धृतवान्। ऊपर में अर्थ इधर आ रहा है या ऊपर में अर्थ दूसरा? यहाँ है कूपात, ये सकर्मक नहीं है। उदकम ये सकर्मक है, उदकम ये कर्म है, पादम कर्म है। देवदत्तः पादम उदायंस्त इत्यत्र पादम इति कर्म, देवदत्तः कर्ता, उदायंस्त इति सकर्मकः यमधातुः, कर्मणा सह वर्तते। आत्मनेपदं कथं भवति? यदि सकर्मकः भवति यमधातुः, आङ्मो यमः इति न स्यात् खलु इति चेत् सत्यं नास्ति। परन्तु सकर्मकेभ्यः अपि यमधातोः परः आत्मनेपदं भवति इत्युक्तम्। अवगतं वा? यमोगन्धने अग्रे विभाषोपयमने, अयमेव यमधातुः यदा उपयमने अर्थे भवति, अर्थकः भवति, तदा विकल्पेन सिचः कित्वं भवति इति सूत्रार्थः। पदच्छेदः विभाषा इति अव्ययम्, उपयमने इति सप्तमी, यमः सिच कित् आत्मनेपदेषु एतत् सर्वम् अनुवर्तते। का वृत्तिः? यमेः धातोः उपयमने वर्तमानात् परः सिच् प्रत्ययः विभाषा कित् भवति कदा? आत्मनेपदेषु परतः। यमधातोः परः सिच्, तस्मात् परः आत्मनेपदं यदि भवति तदा तस्य सिचः कित्वं भवति। यदि यमधातुः उपयमने अर्थे भवति चेत्। अवगतं वा? उपयमनं नाम, उपयमनं स्वीकरणं, विवाहः, दारकर्म, पाणिग्रहणम् इत्यर्थः। विवाहः इत्यर्थः। उपयमने अर्थे नाम विवाहे अर्थे, पाणिग्रहणे अर्थे यदा यमधातुः भवति तदा विकल्पेन कित्वं भवति तस्य। उपाद्यमस्वकरणे इति आत्मनेपदम् एकं सूत्रम्। उपाद्यमस्वकरणे ज्ञाश्रयस्परदृशां सनः नानोज्ञः इति एवं क्रमः। प्रथमाध्यायस्य तृतीयपादे इदं सूत्रम्। उपाद्यमस्वकरणे, उपात् उपपूर्वात् यमः, स्वकरणे यदा विवाहः, स्वकरणं नाम विवाहः, स्वीकारः इत्यर्थः। अस्मिन् अर्थे यदा यमधातुर्भवति तदा आत्मनेपदं भवति। यदा आत्मनेपदं तदा विभाषोपयमने इति विकल्पेन कित्वम्। उपायत उपायंस्त कन्याम्, एवं उपायत अथवा उपायंस्त भार्याम्, कन्याम् ऊढवान् इत्यर्थः।
अवगतं वा? आम्। यदा कित्वं भवति तदा अनुनासिकलोपः, यदा कित्वं नास्ति तदा अनुनासिकः तथैव तिष्ठति। एतेन विभाषोपजमने इति सूत्रमपि परिसमाप्तम्। अग्रे स्थाघ्वोरिच्च। इदानीं लुङ्लकारस्य विषये चर्चा क्रियते। लुङ्लकारे एकैकस्यापि धातोः किं किं भवति इति विचार्यते। इदानीम् आकारान्ताः धातवः एते, एवं वा? स्था इति आकारान्तः धातुः। अन्यः घुसंज्ञकाः स्था च घु च इति स्थाघू तयोः स्थाघ्वोः। स्थाघ्वोः इति षष्ठी द्विवचनम्, इत् एकवचनं, प्रथमा एकवचनं, च इति अव्ययम्। किं किम् अनुवर्तते? सिच् कित् आत्मनेपदेषु इति अनुवर्तते। अर्थः किम्? आत्मनेपदेषु परतः स्थाघ्वोः, क्षम्यताम्, आत्मनेपदेषु परतः सिचः कित् स्यात्, स्थाघ्वोश्च स्थाघ्वोः इकारादेशश्च इत् च। तिष्ठते नाम स्था धातोः घुसंज्ञकानां च इकारश्च अन्तादेशः सिच्च कित् भवति आत्मनेपदेषु परतः। अवगतं वा? धातोः आकारस्य, स्था इति आकारस्य इकारादेशो भवति, सिच् प्रत्ययः कित् भवति। एवं घुसंज्ञकाः, उदाहरणार्थं दा इति धातुः, दा धातोः आकारस्य इकारादेशो भवति, सिच् प्रत्ययः कित् च भवति। उदाहरणेन स्पष्टीभवति। उदाहरणं किम्? स्था धातोः उपास्थित, उपास्थिशाताम्, उपास्थिशत। स्था धातुः कीदृशः? परस्मैपदे अस्ति वा आत्मनेपदे अस्ति वा? परस्मैपदी, एवं वा? तिष्ठति, तिष्ठति इति रूपं तस्य। स्था धातुः तिष्ठति इति रूपम्। आत्मनेपदे अयं योगः, आत्मनेपदे इदं कार्यं भवति, एवं वा? स्थाघ्वोरिच्च इति सूत्रं कुत्र प्रवर्तते? आत्मनेपदे प्रवर्तते। स्था धातुः कदा आत्मनेपदी भवति? समवप्रविभ्यस्थः इति एकं सूत्रम्। सम अवप्रवि इति एभ्यः परः स्था धातुः किं भवति? आत्मनेपदी भवति, अथवा स्था धातोः परः आत्मनेपदं भवति इति सूत्रम्। समवप्रविभ्यस्थः, अस्य अनन्तरम् अत्र अस्ति वा? सम अवप्रवि सन्ति वा उपसर्गाः तादृशाः? न सन्ति। तर्हि समवप्रविभ्यस्थः अग्रे प्रकाशनस्ते यात्ययोश्च। समप्रविभ्यस्थः प्रकाशनस्य उपान्मन्त्रकरणे, अस्य अनन्तरम् अकर्मकाच्च। अकर्मकाच्च इति सूत्रस्य इदम् उदाहरणम्। उपान्मन्त्रकरणे इत्यस्य अनन्तरम् अकर्मकाच्च इति सूत्रं वर्तते। यदा स्था धातुः अकर्मको भवति तदा उपपूर्वकात् स्था धातोः आत्मनेपदं भवति इति सूत्रार्थः। पश्यामः। उपपूर्वक स्था धातोः लुङ्लकारः इदानीम् आत्मनेपदं कथं भवति इति चेत् उपान्मन्त्रकरणे इत्यनुवर्तमाने अकर्मकाच्च इति तङ्। उपपूर्वकात् अकर्मकात् स्था धातोः आत्मनेपदं भवति, उपपूर्वक स्था धातुः आत्मनेपदम्। अयम् अडागमः लुङ्लकारसम्बन्धी, लुङ् लङ् लृङ् षडदात्तः। उप अस्था त इति स्थितिः। अग्रे उपास्था सिच् त। अनेन सूत्रेण स्थाघ्वोरिच्च इति सूत्रेण सिचः कित्वं भवति, तेनैव सह
स्था इत्यस्य धातोः इकारादेशश्च भवति। स्था इति आकारस्य इकारादेशः। उपास्थ स्वादङ्गात् त ह्रस्वादङ्गादिति सरोपः उपास्थित इति रूपम्। अवगतं वा? जो पिछले सूत्र था विभाषोपमय उभाषोपयमने, विभाषोपयमने, उसमें कौन सा सूत्र से वो आत्मनेपद हुआ? आङ्वयमहनः। आङ्गोयमः, आङ्गो नहीं, समुदाङ्घ्यो यमो ग्रन्थे, क्षम्यतां, तदेव वा? आङ्वयमहनः इत्येव। आङ्वयमहनः, सत्यं, तदेव। यमोगंधने विभाषोपयमने दोनों सूत्र, दोनों में यम का आंगो यमहन है, इस सूत्र से आत्मनेपद। सत्यं सत्यं। उपास्थित उपास्थिशाताम् उपास्थिशत। अवगतं वा? घुसंज्ञकाः एतेषामपि एतेभ्यः परः सिच् कित् भवति, एतेषां च इकारादेशः भवति इति रूपम्। अदित अधित इति रूपद्वयम्। एकैकस्य धातोः। अदित धातुः कः? दुदाय्। दुदाय् इत्यस्य दा, दुधाय् इत्यस्य धा, उभयोरपि अदित अधित इति रूपद्वयम्। दुदायि इत् अस्ति इति कारणेन उभयपदी। यदा लुङ्लकारात् आत्मनेपदं भवति तदा इदं रूपम्। अडागमः दा धातुः सिच् त स्थाघोरिच्च इति सूत्रेण सिचः कित्वं भवति, आकारस्य इकारादेशो भवति। एवं वा? अग्रे इति सलोपः अदित इति रूपम्। अवगतं वा? अदित अधिशाताम् अधिशत एवं रूपम्। एवं अधित अधिशाताम् अधिशत धातोः। उपास्थित उपास्थिशाताम् उपास्थिशत स्था धातोः। उपास्थिताः उपास्थिशाताम् उपास्थिध्वम् उपास्थिषि उपास्थिष्वहि उपास्थिष्महि। दा धातोः घुसंज्ञकस्य अदित अधिशाताम् अधिशत, अदिथाः अधिशाताम् अधिध्वम् अधिषि अधिष्वहि अधिष्महि। अवगतं वा? स्था घु उभयोरपि। इदानीं तिष्ठतेः घुसंज्ञकानां च इकारादेशः यः क्रियते स्थाघोः इत् च इति। एवं वा? स्थाघोः इत् च इति उच्यते, इकारादेशश्च भवति इत्युच्यते। एतेभ्यः परः सिच् प्रत्ययः कित् भवति, तेनैव सह अस्य धातोः आकारस्य इकारादेशोऽपि भवति इति सूत्रार्थः वर्णितः। इदानीं प्रश्नः क्रियते, स्थाघ्वोः इ च इति उच्यताम्, इच्च इति किमर्थम्? तपरकरणं किमर्थम्? अवगतं वा? प्रश्नः, तपरः किमर्थं क्रियते? इत् इति इकारस्य तपरकरणं किमर्थम् इति चेत्, इत् इति तपरकरणं दीर्घनिवृत्त्यर्थं कृतम्। आन्तरतम्यात् दीर्घस्य दीर्घः न स्यात् इति। इदानीं धातुः कीदृशः अस्ति? स्था इति आकारान्तः। घुसंज्ञकाः ते अपि आकारान्ताः, एवं वा? दीर्घान्ताः। दीर्घस्य विधीयमानः इकारादेशः सोऽपि दीर्घ एव स्यात्, स्थानेन्तरतमः इति। किम् इष्यते रूपम्? अदित अधिशाताम् अधिशत इति ह्रस्वान्तस्य श्रवणं ह्रस्वस्य श्रवणं स्यात् इति।
किं प्राप्नोति दीर्घस्य श्रवणं प्राप्नोति अधीत अधीशाताम् इति दीर्घः प्राप्नोति किमर्थम् आन्तरतम्यात् दीर्घस्य दीर्घः स्यात् इति दीर्घनिवृत्त्यर्थं तपरकरणं क्रियते तेन तत्कालानामेव ग्रहणं स्यात् इति अवगतं वा हा इदानीं प्रश्नः क्रियते तस्य उपरि मास्तु एवं तपरकरणं मास्तु दीर्घनिवृत्त्यर्थं तपरकरणं मास्तु तर्हि दीर्घस्य प्रसक्तिः कथं वार्यते इति चेत् एकं सूत्रमस्ति घूमास्थागापा जहाति सां हलि इति एकं सूत्रं कृपया पश्यन्तु तत् सूत्रं कुत्र अस्ति षष्ठाध्यायस्य चतुर्थे पादे इदं सूत्रमस्ति घूमास्थागापा जहाति सां हलि इति तत्सूत्रं किं वदति हलादौ कितिङिति एतेषाम् अङ्गानाम् ईकारादेशो भवति इति लब्धं वा सूत्रम् आम् तत्र ई इति अनुवर्तते कुतः ई इति अनुवर्तते ईद्यति से ईद्यति पिछला सूत्र ईद्यति ईद्यति इति अस्मात् सूत्रात् ई इति अनुवर्तते अस्य अनन्तरम् इदं सूत्रं घु इत्युक्ते घुसंज्ञकानाम् अङ्गानां मा स्था गा पा हा इति एतेषाम् अङ्गानां हलादौ कितिङ् इति किं स्यात् ईकारादेशः स्यात् इति उच्यते इदानीं स्थाघ्वोरिच्च इति सूत्रमस्ति अस्ति वा अत्र यदि इकारादेशः नास्ति तदा किं स्यात् स्थाघ्वोः इति सूत्रं स्यात् स्था धातुः अन्यथा घुसंज्ञकाः ये धातवः तेभ्यः परे तेभ्यः अनन्तरं सिच् प्रत्ययस्य कित्वं भवति इति उच्यते एवं वा तदा किं स्यात् केवल सिच् विधानेन सिचः कित्वविधानेन किं भवति ईकारादेशः प्राप्नोति केन सूत्रेण घूमास्थागापा जहाति सां हलि उदाहरणार्थं दीयते इति एकं रूपं दीयते कदा भवति इदं कस्य इदं रूपं दा इति धातोः दीयते इति रूपम् एवं वा कदा कर्मणि प्रयोगे यक् प्रत्ययः यदा भवति विकरणप्रत्ययः सः कित् अस्ति हलादिरपि अस्ति अतः किं भवति ईकारादेशो भवति घूमास्थागापा जहाति सां हलि इति सूत्रेण अतः दीयते इति एवं वा इदानीं सः आक्षेप्ता किं वदति स्थाघ्वोरिच्च इत्यत्र इत् इति तपरकरणं किमर्थं मास्तु इति तपरकरणं यः करोति सूत्रकारः किं वदति न तपरकरणम् अवश्यं कर्तव्यं नो चेत् दीर्घः प्राप्नोति आन्तरतम्यात् आकारः दीर्घः अस्ति तस्य स्थाने विधीयमानः आदेशः सोऽपि दीर्घः स्यात् इति तं प्रतिवक्ति नास्ति तथा यदि दीर्घ एव इष्टः स्यात् तर्हि इकारस्य विधानमपि न कुर्यात् कुतः तर्हि ईकारः कथं स्यात् इति चेत् ईकारः घूमास्थागापा जहाति सां हलि इति सूत्रेण एव ईकारादेशः प्राप्नोत्येव एवं वा यदि आपको ईकार ही करना होता दीर्घ के स्थान में आदेश होने वाला ईकार ही होता तो उसके लिए स्थाघ्वोः इतना ही सूत्र काफी है सिच को आप कित करेंगे तो घूमास्थागापा जहाति सां हलि इस सूत्र से ही ईकार आदेश हो जाएगा उसको अलग से पुनः इकार आदेश करके उसको आंतरितम से दीर्घ ईकार करने का कोई मतलब ही नहीं है वो व्यर्थ है दीर्घः यदि अपेक्षितश्चेत् दीर्घ एव अपेक्षितश्चेत् तर्हि घुमास्थागापा जहाति सां हलि इति सूत्रेणेव दीर्घः सिद्ध्यति एवं दीर्घे सिद्धे पुनः इकार विधानं करोति किं ज्ञापयति
किमर्थम् एवं करोति सूत्रकारः इति चेत् दीर्घः मास्तु ह्रस्वः अस्तु। अत्र लुङ्लकारे सिच् प्रत्यये परे स्थाधातोः भूसंज्ञकेभ्यश्च किं स्यात् भूसंज्ञकानां च इकारादेश एव स्यात्, ह्रस्व एव स्यात्, दीर्घः मास्तु। नो चेत् गुमास्थागापाचहाति सामित्य हले इति सूत्रादेव ईकारं विदध्यात्। अवगतं वा? आम् आम्। घूमास्तागापाचहाति सामहले इति हलिक् इति ईत्वे प्राप्ते स्ताग्धोः इति इकारविधानं दीर्घं बाधते। नार्थः तपरकरणेन, तपरकरणं मास्तु। ई इत्येव उच्यन्ते। ई इति वचनमात्रेणापि दीर्घः न भवति, ह्रस्व एव भवति। अस्तु, दीर्घे प्राप्ते ह्रस्वविधानं दीर्घं बाधेत, न तु प्लुतम्। अतः प्लुतबाधनार्थं तपरकरणम् अवश्यं कर्तव्यम् इति तपरकरणवादी वदति। न अत्र अवश्यं तपरकरणं कर्तव्यं। दीर्घः मा भूत् इति इकारः उक्तः, सः दीर्घं बाधेत, ईकारं बाधेत नाम। परन्तु प्लुतं बाधते इत्यत्र गमकमस्ति वा? अस्ति वा गमकम्? प्लुत तो नहीं आ रहा है ना, प्लुत नहीं, ऐसा है, आप तो तपरकरण करते नहीं। हाँ, वाक घो ई इतना ही करते हैं आप। ई करने से दीर्घ क्यों नहीं हो रहा है? इसके जवाब में आपने बताया, अगर ई कार ही होता, चाहिए होता, तो घूमास्थागापा जहाति संभली इस सूत्र से ही कर देते वो। तो ई कार तो नहीं होगा। चलो, प्लुत क्यों नहीं होगा? प्लुत भी तो हो सकता है। इत्युक्ते अब आंतरितम की परीक्षा तो हम करेंगे नहीं। आकार जो दीर्घ है उसको अनंतरतम यानी जो सदृशतम नहीं है ऐसा इकार तो हम कर रहे हैं, तो इकार ही होगा, इस पर क्या नियम है? प्लुत भी तो हो सकता है। समझ गए? अत्र तावत् स्थाभू इति अनयोः इकारविधानेन किं कृतम् इति चेत् अत्र स्थानेन्तरतमः इति सूत्रं न प्रवर्तते इति तु ज्ञापितम्। एवं वा? यदि आकारः दीर्घः तत्स्थाने विधीयमानः आन्तरतम्यात् ईकार एव स्यात्, इदं सूत्रमेव न कुर्यात्। घुमास्थागापाच हाति सामहलि इति तस्मादेव सूत्रात् ईकारः प्राप्नोति। अतः तत्सूत्रं प्रदर्श्य घुमास्थागापाच हाति सामहलि इति एतत् सूत्रं प्रदर्श्य किं कृतम् इति चेत् अत्र सदृशतमः भवति इति नियमः नास्ति इति उक्तम्। यदि सदृशतमः नास्ति तर्हि दीर्घस्य ह्रस्व एव भवति इति नियमः कथं? प्लुतः अपि प्राप्नोति। यदि प्लुतः प्राप्नोति तं बाधितुं कश्चन यत्नः करणीयः। सोऽयं यत्नः क्रियते तपरकरणं नाम। तपरकरणं क्रियते, एतेन प्लुतस्य वारणं भवति। प्लुत कौन सा सूत्र से आ सकता है? प्लुत वही बताते हैं। ये नहीं है, आप प्लुत का जो डर है आपको, इसके ये डरने की जरूरत नहीं है, क्योंकि प्लुत भी तो कुछ ही विषयों में कहा गया है, हर जगह प्लुत जाता नहीं है। हाँ, दूरात धूते, ऐसे ऐसे कुछ विषय हैं जहां पर प्लुत का विधान किया हुआ है। तो जहां जहां पर विहित है प्लुत, वहीं पर होंगे प्लुत, हर जगह प्लुत नहीं जाता है। तो इसी को समाधाता सवाल करने वाला पुनः आक्षेप सवाल करता है। देखें, प्लुतः निर्दिष्ट विषयकः न सर्वत्र प्रवर्तते। हाँ, अस्मिन् निर्दिष्टे विषये प्लुतः प्रवर्तते, अन्यत्र न प्रवर्तते। इदानीं तिङन्तेषु अथवा तिङन्ते मध्ये स्थितस्य इकारस्य प्लुतः भवतु इति कश्चन योगः नास्ति, न कश्चित् योगः वर्तते तादृशः। अतः प्लुतबाधनार्थं तपरकरणम् इति न कर्तव्यम्। इत्युक्ते दीर्घवादनार्थमपि नास्ति तपरकरणं, प्लुतबाधनार्थमपि नास्ति तपरकरणम्। इत्युक्ते तपरकरणस्य प्रयोजनं नास्ति इत्येव।
स्थाघो ई च स्थाघोरि च इति वक्तुं शक्यते। अवगतं वा? आम्। अन्यदपि एका युक्तिः वर्तते अत्र। भाव्यमानः अण् न सवर्णान् गृह्णाति इति। अयम् इकारः विधीयते, विधीयमानः अण् किं न भवति? सवर्णान् न गृह्णाति। अणुदित् सवर्णस्य च अप्रत्ययः इत्युक्तम्। अप्रत्ययः इति शब्दस्य का अर्थः? अविधीयमान अण्। हाँ, विधीयमान अण् का क्या मतलब? वो सवर्णों का ग्रहण नहीं कराता। जो अविधीयमान अण् है वो तो सवर्णों का ग्रहण करेगा, है ना? तो इदानीं विधीयमानः अण् कः? स्थाघ्वोरिच्च इत्यत्र इकारः। अयं विधीयमानः अण् अतः स्वसवर्णान् दीर्घादीन् न गृह्णाति। दीर्घस्य ग्रहणमपि न भवति, प्लुतस्यापि ग्रहणं न भवति, केवलस्य ह्रस्वस्य एव विधानं भवति। अवगतं वा? अतः प्लुतबाधनार्थम् अथवा दीर्घबाधनार्थं तपरकरणं कर्तव्यम् इति नास्ति। तपरकरणं प्रत्याख्यातम्। अवगतं वा? जो इकार है ये विधीयमान अण् है। हाँ जी। तो इसीलिए सवर्णों को ग्रहण नहीं करेगा। हाँ, अतः डरने की जरूरत नहीं है, दीर्घ हो जाएंगे, प्लुत हो जाएगा। तो बिना भी तपरकरण से आप केवल इकार का ही ग्रहण कर पाएंगे, एकमात्रा कालिक। इदमेव अथवा अयमेव विषयः श्लोकरूपेण उच्यते। इच्चकस्य तकारे त्वं दीर्घो मा भूत् ऋतेऽपि सः अनन्तरे प्लुतो मा भूत् प्लुतश्च विषये स्मृतः। इच्चकस्य तकारे त्वम्, इच्च स्थाघ्वोरिच्च इत्यत्र इच्च इति कस्य हेतोः तकारे त्वं क्रियते? तकारः तकारश्चासौ इत् तकारेत्, तस्य भावः तकारे त्वं। तकारे त्वम् इत्युक्ते तकारे त्वं किमर्थं क्रियते इति चेत् आदेशेषु दीर्घः मा भूत् इति समाधाता वक्ति। आन्तरतम्यात् स्थानेन्तरतमः इति आकारस्य दीर्घः ईकारः प्राप्नोति। दीर्घः मा भूत् इत्येवमर्थं तकारे त्वं कृतम् इति चेत् मास्तु, तथा नास्ति। ऋतेऽपि सः तकार तपराभावे अपि तपरकरणाभावे अपि अयं दीर्घः न भवति। कुतः? यदि दीर्घ एव इष्टः स्यात् घूमास्थागापा जहाति सांहले इति तेनैव दीर्घमिति दद्यात्। एवं घुमास्थागापा इति सूत्रेण दीर्घे प्राप्ते ह्रस्वविधानं किं करोति? अत्र दीर्घं बाधते। अयं ह्रस्वः दीर्घं बाधते, अतः दीर्घबाधनार्थं तपरकरणं न कर्तव्यम्। ऋतेऽपि सः विनापि तपरेणापि दीर्घबाधनं भवति इति। अवगतं वा? इच्चकस्य तकारे त्वं दीर्घो मा भूत् ऋतेऽपि सः विनापि तपरेण तपरकरणं विनापि तपरकरणं किं न भवति? दीर्घो न भवति। कुतः? यदि दीर्घ एव इष्टः तर्हि विनापि इकारेण दीर्घसिद्धिरस्ति। एवं वा? अतः दीर्घः न भवति। अनन्तरे प्लुतो मा भूत्, इदानीम् ई इति उच्यते। इदानीम् अनन्तरादेशः भवति, नाम अन्तरतमः भवति इति नास्ति, अनन्तरः भवति इत्युच्यते। असदृशतमः भवति इति। आकारस्य अनन्तरः इत्युक्ते असदृशः। ह्रस्व एव स्यात् इति नियमाभावात् प्लुतः स्यात्, प्लुतः अपि स्यात्, प्लुतः स्यादेव इति न, प्लुतः अपि स्यात्। एतादृशः प्लुतः मा भूत् इत्येवमर्थं तपरकरणं कृतम् इति कश्चन पुनः तपरकरणस्य
तपरकरणवादी इति वदति तं प्रति पुनः उक्तः प्रश्न किमिति प्लुतः प्लुतश्च विषये स्मृतः प्लुतः चकारः तु अर्थे प्लुतस्तु विषये स्मृतः प्लुतः विषये निर्दिष्टविषये स्मृतः विहितः अतः सर्वत्र न गच्छति अत्र यस्मिन् विषये प्लुतः उक्तः तस्मिन्नेव गच्छति अस्मिन् विषये नोक्तः अदित अदित अथवा उपास्थित इत्यादिषु प्लुतः नोक्तः अतः स्थाघोरिच्च इति सूत्रे इकाराभावे अपि तपरकरणाभावे अपि प्लुतः न भवति। अवगतं वा? इच्चकस्य तकारे त्वं दीर्घो मा भूत् ऋतेऽपि सः अनन्तरे प्लुतो मा भूत् प्लुतश्च विषये स्मृतः। एतेन स्थाघोरिच्च इति सूत्रमपि समाप्तम्। अवगतं वा? अस्तु, अत्र कक्षां परिसमापयामः।